चंपायन उवाच प्रत्याख्यातो राजपुत्र्या सुदेष्णांकी च को ब्रवीत अमर्यादेन कामेन घोरेणाभिपरिप्लुत यथा कैकेयी सैरन्ध्रा समेयान् तद्विधीयताम् ताम सुदेष्णो परीप्स्यस्व माहं प्राणान् प्रहासिषम् तस्य ताम बहुशः श्रुत्वा वाचं विलपतस्तदा विराट महिषी देवी कृपाञ्चक्रे मनस्विनी स्वमर्थम् अभिसंधाय तस्यार्थमनुचिन्त्य च उद्वेगं चैव कृष्णाया सुदेष्णासूतमब्रवीत् पर्विणीं त्वं समुद्दिश्य सुरामन्नं च कारय तत्रैनां प्रेषयिष्यामि सुराहारीं तवान्वित्कम् तत्र सम्प्रेषिता मेनां विजने निरवग्रहां सान्त्वयेथा यथा कामं सान्त्व्यमानारमेत्य कीचकस्तु गृहं गत्वा भगिन्या वचनात् तदा सुरामाहारयामास राजर्हं सुपरिश्रुताम् आजौरम्भं च शुभ्रंशं बहुंश्चोच्चावचान् मृगान् कारयामास कुशलैरन्नं पानं सुशोभनं तस्मिन् कृते तदा देवी कीचकेनोपमन्त्रिता सुदेष्णा प्रेषयामास सैरन्ध्रीं कीचकालयं सुदेष्णोवाच उत्तिष्ठ गच्छ सैरन्ध्री कीचकस्य निवेशनं पानमानय कल्याणी पिपासा मां प्रबाधते द्रौपद्युवाच न गच्छेयमहं तस्य राजपुत्रिनिवेशनं त्वमेव राज्ञे जानासि यथा स निरपत्रपः न चाहमनवद्याङ्गी तव वेश्मनि भामिनि कामवृत्ता भविष्यामि पतीनां व्यभिचारिणी त्वं चैव देवि जानासि यथा च समयः कृतः प्रविशन्त्या मया पूर्वं तव वेश्मनि भामिनि कीचकस्य सुखे शान्ते मूढो मदनदर्पितः सोऽवमंस्यति मां दृष्ट्वा न यास्ये तत्र शोभने सन्ति भव्यस्तव प्रेष्या राजपुत्रिवशानुगाः अन्यां प्रेषय भद्रन्ते स हि मामवमंस्यते सुदेष्णोवाच नैव त्वां जातु हिंस्यात्स इतः सम्प्रेषितां मया वैशम्पायन उवाच इत्यस्याः प्रददौ कांस्या सपिधानं हिरण्मयं सा शङ्कमाना रुदति दैवं शरणमयुषी प्रातिष्ठत सुराहारी कीचकस्य निवेशनं द्रौपद्युवाच यथाहमन्यं पाण्डुभ्यो नाभिजानामि कञ्चन
tena satyena mam praptam kichako mava shekrutha vaishampayana uvacha upatishthata sa suryam muhurtam abalatata satasyastanu madhyaya sarvam suryo vabuddhavan antarhitantatastasya raksho rakshartamadishat tachainanna jahat tatra sarvavastha svanindhitam tam rugimivat vitrastam drushtva krishnam samipagam udatishthan mudasuto navam labdhveva paraga iti shri mahabharate virata parvani chaturdashodhyayah.